विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये व्यासं वसिष्ठनमस्कारं शक्तिपौत्रमकल्मषं पराशरात्मजं वन्दे सुखदातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वविष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ओं नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनान् च सर्वशः युधिष्ठिरश्शान्तनवं पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कर्मकर्मं च तवाप्निर्माणवा शुभं को धर्मः सर्वधर्माणां भवतः परमो मदः किञ्च जन्तुर्जन्म संसारबन्धनात् श्रीभीष्म उवाच जगत्प्रभं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चये नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमश्चिञ्च यजमानस्तमेव च अनाधिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथम् अद्भुतं सर्वभूतमहोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकृतमामतः यद्भक्त्या पुण्डरीकाक्षं सर्वैरन्मेन नरः सदा परमम्यो महत्तेज परमम्यो महत्तपः परमम्यो महद्ब्रह्म परमम्यपरायणं पवित्राणां पवित्रम्यो मङ्गलां च मङ्गलं दैवतं देवतानां च भूतानां यवेत्पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेव योक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु भयावहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुप्तधा देवो भगवान् देवकीसुतः अमृतांशुभवो बीजं शक्तिर्देवकीनन्दनः त्रिसामाहृदन्तस्य शान्तिर्देवि नियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरं गणेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुपरमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भवन्ति बीजं देवकीनन्दनषष्ठेति शक्तिः उद्भवक्षोभनो देव इति परमो मन्त्रः शङ्खबृह्मन्तिकी चक्रीति कीलकं शान्तगन्धर्वागधाधर इत्यस्त्रं स्थिताङ्गपाणिरक्षोभ्य इति नेत्रं प्रसामः सामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनकालेति दिग्बन्धः श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामजपे विनियोगः ध्यानं क्षीरोदन्वप्रदेशेषु च मणिवरसत्सैकतै मौक्तिकानां मालाकृष्णासनस्फटिकनिभैमौक्तिकैमण्डिताङ्गः शुभ्रैरभ्रैररभ्रैरुपरिवृजते मुक्तपीयूषवर्षैः आनन्दीन पुण्यादयगदा नलिनगदशङ्खपाणिर्मुकुन्दः भूपादौ यस्य नाभिवेदितस्वचन्द्रसूर्योच्चनेत्रे कर्णावाशा शिरौद्यौमगविदानो यस्य भास्तेमब्धिः अन्तस्थं यस्य विश्वं समरकगोभोजि गन्धर्वदैत्यै चित्रं ब्रह्मं यतेदं त्रिभुवनवपुषं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्वासिताङ्गं पुण्योपेतं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथं नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सकसीरुभेक्षं सहारवक्षशाविकौस्तुभं नमामि विष्णुं शेषाचतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनवं श्याममायताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्गतवक्षसं रुक्मिणीसत्यभामाभ्यां सहितं कृष्णमाश्रये ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतमुद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमाङ्गतिः अव्ययपुरुषसाक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदाम्नेता प्रधानपुरुषेश्वरः नारसिंहः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थानुद्भूतनिरव्ययः सम्भवो भावनो भर्ता प्रभुरीश्वरः स्वयं भूषम्भुरादित्यपुष्कराक्षमहास्वनः
अनाधिनिरधाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो वरप्रभुः विश्वकर्मा मनस्पष्टास्तविष्ठस्तविरोद्रोः अग्रः शाश्वतकृष्णो लोहिताक्षप्रवर्धनः बभूतस्त्रबुद्धाम पवित्रं मङ्गलं परम् ईशानः प्राणतत्प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमे धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञ कृतरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजाभवः संवत्सरो व्याल प्रत्यय सर्वदर्शनः अजः सर्वेश्वर सिद्धः सिद्धिः सर्वादिरच्युतः वृषागमनमेयात्मा सर्वयोगविनश्रुतः वसुर्वसुनां सत्यः समात्मा संयतः समः अमोघः पुण्डरीकाक्ष वृषकर्मा वृषकृतिः रुद्रो बहुशः बभ्रविषयो नश्युचिशवाम् अमृतशाश्वतस्थाणुर्वरारोहा महात्तपः सर्वतः सर्वयुद्धानुष्युक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृतकृतः चतुरात्मा चतुर्व्यूह चतुर्दृष्ट चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदाधजः न भोगजयो जयता विश्वयोगत्पुनर्वसो भुवेन्द्रो वामप्रांशनमो शुचिरोचितः अतीन्द्रः संग्रहः संग्रहदात्मानीयमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्य महाशक्तिर्महाद्युतिः अनिर्दृश्य पुरुषीमानमय्यात्मा महादृतुः महेश्वासो महीभर्ता श्रीनिवासस्सतां गतिः अनिरुद्धस्वरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभस्वतपा पद्मनाभः प्रजापतिः अमृतः सर्वदः सन्धाता सन्धिमास्त्रः अजो धर्मशास्त्र विशुद्धात्मा सुरारिः गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्वर्गी वाचस्पतिरुधारधी अग्रनीग्रामनिश्रीमान् न्यायो नेता समेरणः सहस्रमूर्धः विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवर्तात्मा संवर्तः संप्रमर्दनः आसंवर्तमौलानि धरणी धरणीधरः सुप्रसादप्रसन्नात्मा विश्वदुः सत्कर्ता सुकृतस्सादुर्जन्तुर्नारायणोन्नरः असंख्येयो प्रमेयात्मा विशिष्टशिष्टकुच्युः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदस्सिद्धिसानः वृषा हि वृषभो विष्णुर्वृषभ्रवाक्षोदरः वर्धनोवर्धमानश्च विविक्तश्चितिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो वृद्धरूपः शिवि विष्णुप्रकाशनः ओजस्तेजोदृधः प्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरमन्त्रचन्दान् शुद्धस्करद्युतिः अमृतांशुद्भवो शशपतिसुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवनः पवनोलः कामः कामकृत्कामतः कामः कामप्रदप्रभुः युगादिकृतिकावर्तो नैकमायो महाशनः अदृशो वृत्तरूपस्य शतजन्तजित् इष्टो विशिष्टशिष्टेश शिखण्डीनर्जो वृषः क्रोधः क्रोधकर्ता विश्वभावर्महीधरः अजुतप्रेतप्राणप्राणदो वसमार्गः अपाणदिष्टात्मा प्रतिष्ठितः स्कन्दस्कन्धरवर्यो वरदो वायुवानः वासुदेवो बृहद्वामरादिदेवो पुरन्दरः अशोकस्थानरस्थानः शूरशौर्यजनेश्वरः अनुकूलशलावर्त पद्मी पद्मविभेक्षणः पद्मनाभो अरविन्दाक्ष पद्मगर्भशरीरभृत् महादरुद्धो वृद्धात्मा महाक्षोभटध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वो लक्षणलक्षण्यो लक्ष्मीवान् समयुञ्जेयः इक्षरो रोहितो मार्गो हेतुर्दामोदरः महीधरो महाभागो वेगवर्णताक्षणः उद्भवक्षो वनोदेव श्रीगर्भपरमेश्वरः करणं कारणं कर्ता विकर्ता कर्मवृहः व्यवसाय व्यवस्थानः संस्थानस्थानोद्भवः परध्रिपरमस्पष्टतुष्टपुष्टशुभेक्षणः रामो विरामो विरतो मार्गो नयोनयोनयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषप्राणप्राणतप्रणवप्रदो हिरण्यगर्भक्षत्रिज्ञो व्याप्तो वायुर्वक्षजः ऋतुसुदर्शनकालपरमेष्ठिपरिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थानस्थानप्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्वर्णस्तविष्टोद्भुर्धर्मयूपो महामतः नक्षत्रणेमि नक्षत्रीक्षमलक्षामः समीयः यज्ञो यज्ञमयज्ञो सदेवतसन्तुष्टतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञानोत्तमं सुहृतस्सुमुखस्सूक्ष्मसुघोषसुतुः मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनस्वपिशोव्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सरो वत्से रत्नगर्भोदनेश्वरः
धर्मगुद्धर्मे समक्षमक्षम् अभिज्ञाता सहस्रांशो विधाता कृतलक्षणः धवस्तिनेमि सत्त्वस्तसिंहो भूतो महेश्वरः आदिदेवो महादेवो देवेश देवगुरुः उत्तरोगो बृहद्गोप्ता ज्ञानगम्यपुरातनः शरीरभूतभुद्भोक्ता कवीन्द्रोभूतिदक्षिणः सोमपौमृतपस्वामपुरुषोत्तमः विनियोजे सत्यसन्धो दाशान् लोचात्मतां पतिः जीवो मयि दासाक्षी मुकुन्दो मितविक्रमः अम्भोनिरन्तात्मा महादर्शनतः अजो महारस्वाभाव्यो जगत्तत्प्रमोदनः आनन्दोऽनन्दनोऽनन्दसत्यमगरविक्रमः मारीचिकपिलाचार्य कृतज्ञमेदिनीपतिः सूरध्याक्ष महाशङ्ककृतान्तपत् महावराहो गोविन्दः कनकाङ्गदी दुर्यो भीरो गहनवृत्तश्चक्रगदाधरः वेदस्वाङ्गो कृष्णधरसङ्कर्षणच्युतः वरुणो वरुणवृक्षपुष्कराक्षो महामनः भगवान् भगानन्दी वनमालीहलायुधः आदित्यो ज्योतिरादित्यसरिसमः सुधन्वाकण्डपर्षद्धर्मधर्मप्रदः द्वेषोत्सर्गरुद्व्यासो वाचस्पतिरेणुजः प्रसामस्सामसस्सामनिर्वाणं भेषजं विशते सन्न्यासमुच्चमिश्रान्तो निष्ठः शान्तिपरायणं शुभाङ्गशान्तिनिश्चेष्टकुमुदकुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्तक्षेमगुच्चिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतां वरः श्रीधश्रीश्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरिश्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षशृङ्गशरानन्दो नन्दर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिसंशयः उद्धीर्णसमर्थशूरः शाश्वतः स्थिरः भूषयो भूषणः भूतिर्विशोकशोकनाशनः अच्चिर्माणच्युतकुम्भो विरुदात्मा विशोधनः अनिरुद्धप्रतिमः कालनेमिः वीरशौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशयाहरिः कामदेव कामपालः कामिकान्तकथामः हरिदर्शभृक्षीमान् वीरो अन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मज्ञब्राह्मणप्रियः महाकर्मा महातेजा महोरगः महाकृतिर्महेज्वा महायज्ञो महावीः सव्ये स्थापति स्तोत्रं सुस्वधारणप्रियः पूर्णपुण्यपुण्यपुण्यगतिर्नामयः नवज्योतिर्तत्तकलो वसुरेता वसुप्रदा वसुप्रदो वासुदेवो वसुनामभिः सत्कृतिः सत्ता सद्भूति सत्प्राणः शूरसेन दृश्येष्ठा संविवासश्रियामणः भूता वासो वासुदेवो सर्वो संयोनः दर्पः दर्पतोद्धरः विश्वमूर्तिर्महामूर्तिर्दीप्तिमूर्तिर्मूर्तिमान् अनेकमूर्तिरप्युक्तो शतमूर्तिर्शतर्णः एको नैकस्य वक्रं किं यत्पद्मनोत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तोत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गो चन्द्राङ्गदे वीरः विष्णुश्रमदशिलाश्चलश्चलः अमानीमानदोमान्यो लोकस्वामित्रिलोकधृगत् सुमेधामेधजोगन्य सत्यमेधाराधरः तेजो वृषोधरः सर्वशस्त्रप्रधाम्बरः प्रग्रहो निग्रहो व्याघ्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिर्चतुर्बाहुः चतुर्व्यूहो चतुर्गतिः चतुरात्मा चतुर्भावो चतुर्वेदिर्वेदपात् समावर्तो निवृत्तात्मा दुर्जयो दुर्गक्रमः दुर्लभोदृगो दुर्वासादुरार्यः शुभाङ्गलोकस्सारङ्गसुगन्तसन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्माकृतागमः उद्भवस्सुन्दरस्सुन्दरत्नमाभस्सुलोचनः अक्रो वादेशृङ्गीजयन्तसौज्जयी सुवर्णमिन्द्रक्षुभ्य सर्वो वागीश्वरेश्वरः महार्गा महागर्ता महाभूता महानिधिः कुमुदकुन्दरकुन्दपर्जन्यपालः अमृताशोमृतपर सर्वोत्तमः सुलभस्सुव्रतसिद्धचतुर्चतुर्धामः निग्रोधोदम्बरोषस्ता चाणुरामनिषोधनः सहस्राच्च सप्तचिदासक्तवानः अमूर्तिगणः भवन्त्य भयनाशनः स्थूलमहान् अदरसूर्यविश्वास्य प्रागुं शापं समर्दनः भार्गवतो योगी योगीश सर्वनाथः आशमश्यामक्षामसुभर्णवायुवाहनं धनुर्धरो धनुर्वेदो दण्डो दमितां नमः अपराजितः सर्वसमो नियन्तानियमो यमः सात्वं सात्विकः सत्यसत्यमहारायणः अभिप्राय प्रियारः प्रेतप्रीतिवर्धनः रवि विलोचनो सूर्य सविता विलोचनः आनन्दवर्धभोक्ता सुखदनेकजोपजः अनिर्वसदामर्षिलोकनिष्ठानमद्भुतः सन्नातसन्नातमः स्वस्ति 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 दक्षिणः अरौधौ कुण्डली चक्री विक्रम्युचिशासनः शब्दादिकशब्दसः शिशिरशर्वरीकरः अक्रूरप्रेषो दक्षिणक्षाम्बरः विद्वत्तमो विद्भ्य पुण्यश्रवणकीर्तनः उत्तारणो दुष्क्रिय पुण्यो दुष्प्रनाशनः वीरः रक्षणः सन्तो जीवनपर्यवस्थितः अनन्तरूपानन्तश्री जयमन्यर्भयावः चतुराक्षोभिरात्मा विदिशो विदर्शो दिशः अनादिबोद्धो लक्ष्मी सूर्यो रुचिराङ्गदः जनजनजन्मादिर्भीमो भीमपराक्रमः नाधारणवे योधाता पुष्पासप्रजावरः
ऊर्ध्वर्गसर्पचारप्राणप्रणवप्रणः प्रमाणं प्राणगे प्राणतल्प्राणदेवनः तत्त्वं तत्त्वविदेहात्मा जन्म मृत्युजरादिगः भूर्भुवः सुत्सुरस्तारः समयताप्रपितामहः यज्ञो यज्ञपतिर्यज्ञा यज्ञाङ्गो यज्ञमानः यज्ञप्रत्यज्ञप्रत्यज्ञी यज्ञप्रत्यज्ञसानः यज्ञादवृत्तिज्ञूयमन्नमन्नादयेव च आत्मयोनिस्वञ्जातौ वैखानस्सामगायनः देवकेनं शिष्टा यतिश्यपापनाशनः शङ्खप्रन्नन्दगी चक्री शान्तमन्त्रभावधाधरस्ताङ्गमयरक्षभ्य सर्वप्रसादः श्री सर्वप्रसादवां नम इति वनमालीगदेशाङ्की शङ्की चक्री जनन्दकी श्रीमान् नारायण कृष्णवासुदेवो भरक्षतु वनमालीगदेशाङ्की शङ्की चक्री जनन्दकी श्रीमान् नारायण कृष्णवासुदेवो भरक्षतु वनमालीगदेशाङ्की शङ्की चक्री जनन्दकी श्रीमान् नारायण कृष्णवासुदेवो भरक्षतु इति कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानां विशेषेण प्रकीर्तितं एदं शृणुयानित्यं निशापि प्रकीर्तये नाशुभं प्राप्नुयात् किञ्चित् सौमित्र्यं च मानवः वेदान्तपरब्रह्मणस्य क्षत्रियौजी भवेत् वैशोधनसमुद्रश्च शूद्रसुखमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मी धर्मार्थी प्राप्नुयात् प्रजां कामाप्नुयात् कामी प्रजार्थी च आप्नुयात् प्रजां भक्तिमान्य सदत्ताय सह संवासुदेवस्य नाम्नां यत् प्रकीर्तये यश प्राप्नोति विघ्नं याति प्रधानमेव च अशांशे प्राप्नोति श्रेय प्राप्नोति नित्यं न भयं कुचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यलोकगुरुमान् बालोपज्ञानगतः रोगात् मुच्यते रोगात् बद्धमुच्यते बन्धनात् भयान्मुच्यते भेदस्तमुच्येदावन्नावदः दुर्गन्यादेराक्षपुरुषोत्तमं सुवर्णामसहस्रेण भक्तिसंहिता वासुदेवाश्रयामात्य वासुदेवपरायणः सर्वपापविरुद्धात्मा याति ब्रह्मसनातनम् वासुदेव भक्तानां विषं विद्यते क्वचित् जन्म मृत्युजराव्याधिभयं नैकोपजायते इमं सामधीयानां श्रद्धा भक्तिसमन्वितः उच्येतात्मा सुरक्षान्ति श्रीतिस्कृतिर्तिभिः क्रोधो न च मश्चर्योऽनोभो नाशभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे दोषदन्तात्मनक्षत्रकन्दुषमहादधिः वासुदेवस्य वीर्येण विदुराग्निमहात्मनः सुरसुरगन्धर्वसक्षुरराक्षसं जगद्वशे वर्तते तस्य सचराचरम् इन्द्रियाणि मनोबुद्धिर्सत्त्वं तेजोबलं प्रति वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञेव च सर्वागमानं मातरा प्रथमं वर्गीकृते आचारप्रमो धर्मस्य प्रवर्तितः प्रचयपितरो देवो महाभूतानि धातवः जङ्गमं चेदं जगन्मानवं योगो ज्ञानं तथा सांख्यं विद्या शिल्पादिकर्म च वेदशास्त्रं विज्ञानं वेद सर्वजनात्मकः एको विष्णुर्भूतं भूतान्येकशः लोकनियाप्यभूतात्मा भगवतविषव्यः एवं समं भगवतो विष्णुर्व्यासेन कीर्तितं पठ्यते च तत्पुरुषस्य प्रापञ्चकानि च विशेषणं जगदेवं जगत्प्राबल्यं भजन्ते पुष्कराक्षं हते यान्तिपराभं ॐ नमः इति अर्जुन उवाच पद्मभद्रविशालाक्षपद्मनाभस्वरोत्तमं भक्तानां कालभोजनार्दनं श्रीभगवानुवाच यामां नाम सहस्रेण स्तोतुमुच्यते पाण्डवः स्वामयेकेन श्लोकेन स्तुतेन संशयो ॐ नमः इति व्यास उवाच वासना वासुदेवस्य वासुदम्भवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तुते ॐ नमः इति पार्वत्युवाच येनापायेन लघुनां विष्णुनामसहस्रं पठ्यते पण्डिते नित्यं स्तोतुमिच्छाम्यहं प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनामतत्तुल्यं रामनामावरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनामतत्तुल्यं रामनामावरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनामतत्तुल्यं रामनामावरानने श्रीरामनामावराननं नम इति ब्रह्म उवाच नमोऽस्तुताय सहस्रमूर्तये सहस्रपादाक्षिशोद्भावे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटिविधारिणे नमः सहस्रकोटिविधारिणे नमो नमः इति सञ्जय उवाच यत्र योगेश्वरः कृष्णः पार्थो धनुर्धरः तत्र श्रीविजयभूतविद्वान् इतरत्र मम श्रीभगवानुवाच अनन्यासन्ते यन्तो मां ये जनः परिभासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि वेगे आर्ताविषन्नाशिषाश्च भीताघोरैश्च व्याप्तिषु वर्तमानां संकीर्त्य नारायणशब्दमात्रमेव दुःखा सुखिनः भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् कर्मणि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि ॐ तत्सत्।